श्रीगुरुभ्यो नमः। वागर्धाविव सम्पृक्तौ वागर्धः प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। శ్రీ శంకర భగవత్పాద విరచిత శివానందలహరి 1వ శ్లోకం నుండి 100వ శ్లోకం వరకు. కళాభ్యాం చూడాలం కృత శశికళాభ్యాం నిజతపః ఫలాభ్యాం భక్తేషు ప్రకటిత ఫలాభ్యాం భవతు మే శివాభ్యామస్తోకత్రిభువన శివాభ్యాం హృది పునర్భవాభ్యామానందస్ఫురదనుభవాభ్యాం నతిరియం గళంతి శంభో త్వశ్చరితసరితః కిల్బిషరజో దళంతి ధీకుల్యా సరణిషు పతంతి విజయతాం దిశంతి సంసారభ్రమణపరితాపోపశమనం వసంతి మశ్చేతో హ్రదభువి శివానందలహరీ. త్రయీవేద్యం హృద్యం త్రిపురహరమాద్యం త్రినయనం జటాభారోదారం చలదురగహారం మృగధరం మహాదేవం దేవం మయి సదయభావం పశుపతిం చిదాలంబం సాంబం శివమతి విడంబం హృది భజే. సహస్రం వర్తంతే జగతి విబుధాః క్షుద్రఫలదాః న మన్యే స్వప్నే వా తదనుసరణం తత్కృతఫలం. హరిబ్రహ్మాదీనామపి నికటభాజామసులభం చిరం యాచే శంభో శివ తవ పదాంభోజభజనం. స్మృతౌ శాస్త్రే వైద్యే శకునకవితాగానఫణితౌ పురాణే మంత్రే వా స్తుతినటనహాస్యేష్వచతురః కథం రాజ్ఞాం ప్రీతిర్భవతి మయి కోహం పశుపతే పశుం మాం సర్వజ్ఞ ప్రధిత కృపయా పాలయ విభో. ఘటో వా మృత్పిండోప్యణురపి చ ధూమోऽగ్నిరచలः పటో వా తంతుర్వా పరిహరతి కిం ఘోరశమనం. వృధా కంఠక్షోభం వహసి తరసా తర్కవచసా పదాంభోజం శంభోర్భజ పరమసౌఖ్యం వ్రజసుధీః. మనస్తే పాదాబ్జే నివసతు వచః స్తోత్రఫణితౌ కరశ్చాభ్యర్చాయాం శ్రుతిరపి కథా కర్ణనవిధౌ. తవ ధ్యానే బుద్ధిర్నయనయుగళం మూర్తివిభవే పరగ్రంథాన్ కైర్వా పరమశివ జానే పరమతః. యథా బుద్ధిः సుక్తౌ రజతమితి కాచాస్మనిమణిః జలే పైష్టే క్షీరం భవతి మృగతృష్ణాసు సలిలం తథా దేవభ్రాంత్యా భజతి భవదన్యం జడజనో మహాదేవేశం త్వాం మనసి చ నమత్వా పశుపతే. గభీరే కాసారే విశతి విజనే ఘోర విపినే విశాలే శైలే చ భ్రమతి కుసుమార్ధం జడమతిః. సమర్ప్యైకం చేతః సరసిజముమానాథ భవతే సుఖేనావస్థాతుం జనైః న జానాతి కిమహో. నరత్వం దేవత్వం నగవన మృగత్వం అశకత పశుత్వం కీటత్వం భవతు ఇహ గత్వాదిజననం. సదా త్వత్పాదాబ్జస్మరణ పరమానందలహరీ. विहारासक्तं चेत् हृदयमिह किं तेन वपुषा। वटुर्वा गेही वा यतिरपि जटी वा तदितरो नरो वा यः कश्चिद्भवतु भव किं तेन भवति। यदीयं हृत्पद्मं यदि भवदधीनं पशुपते तदीयस्त्वं शम्भो भवसि भवभारं च वहसि। गुहायां गेहे वा बहिरपि वने वा द्रिशिखरे जले वा वह्नौ वा वसतु वसतेः किं वद फलम्। सदा यस्यैवान्तःकरणमपि शम्भो तव पदे स्थितं चेद्योगोऽसौ स च परमयोगी स च सुखी। असारे संसारे निजभजनदूरे जडधिया भ्रमन्तं मामन्धं परमकृपया पातुमुचितं। मदन्यः को दीनस्तव कृपणरक्षातिनिपुणः त्वदन्यः को वा मे त्रिजगति शरण्यः पशुपते। प्रभुस्त्वं दीनानां खलु परमबन्धुः पशुपते प्रमुख्योऽहं तेषामपि किमुत बन्धुत्वमनयोः। त्वयैव क्षन्तव्याः शिवमदपराधाश्च सकलाः प्रयत्नात् कर्तव्यं मदवनमियं बन्धुसरणिः। उपेक्षा नो चेत् किं न हरसि भवध्यानविमुखां दुराशा भूयिष्ठां विधिलिपिमशक्तो यदि भवान्। शिरस्तद्वैधात्रं न खलु सुवृत्तं पशुपते कथं वा निर्यत्नं करनखमुखेनैव लुलितं। विरिञ्चिर्दीर्घायुर्भवतु भवता तत्परशिव श्चतुष्कं संरक्ष्यं न खलु भुवि दैन्यं लिखितवान्। विचारः को वा मां विशदकृपया पाति शिवते कटाक्षव्यापारः स्वयमपि च दीनावनपरः। फलाद्वा पुण्यानां मयि करुणया वा त्वयि विभो प्रसन्नेऽपि स्वामिन् भवदमलपादाब्जयुगलं। कथं पश्येयं मां स्थगयति नमः सम्भ्रमजुषां निलिम्पानां श्रेणिर्निजकनकमाणिक्यमकुटैः। त्वमेको लोकानां परमफलदो दिव्यपदवीं वहन्तस्त्वन्मूलां पुनरपि भजन्ते हरिमुखाः। कियद्वा दाक्षिण्यं तव शिवमदाशा च कियती कदा वा मद्रक्षां वहसि करुणापूरितदृशा। दुराशा भूयिष्ठे दुरधिपगृहद्वारघटके दुरन्ते संसारे दुरितनिलये दुःखजनके। मदायासं किं न व्यपनयसि कस्योपकृतये वदेयं प्रीतिश्चेत्तव शिवकृतार्थाः खलु वयम्। सदा मोहाटव्यां चरति युवतीनां कुचगिरौ नटत्याशा शाखा स्वटति झटितिस्त्वैरमभितः। कपालिन् भिक्षो मे हृदयकपिमत्यन्तचपलं दृढं भक्त्या बद्ध्वा शिव भवदधीनं कुरु विभो। धृतिस्तम्भाधारां दृढगुणनिबद्धां सगमनां विचित्रां पद्माढ्यां प्रतिदिवससन्मार्गघटितां स्मरारे मश्चेतस्फुटपटकुटीं प्राप्य विशदां जयस्वामिन् शक्त्या सह शिवगणैः सेवितविभो। प्रलोभाध्यैरर्धाहरणपरतन्त्रो धनिगृहे प्रवेशोद्युक्तः सन् भ्रमति बहुधा तस्करपते। इमं च तश्चोरं कथमिह सहे शङ्कर विभो। तवाधीनं कृत्वा मयि निरपराधे कुरु कृपां। करोमि त्वत्पूजां सपदि सुखदो मे भव विभो। विधित्वं विष्णुत्वं दिशसि खलु तस्याः फलमिति। पुनश्च त्वां द्रष्टुं दिवि भुवि वहन् पक्षिमृगता। मद्दृष्ट्वा तत्खेदं कथमिह सहे शङ्कर विभो। कदा वा कैलासे कनकमणिसौधे सह गणैः वसन् शम्भोरग्रे स्फुटघटितमूर्धाञ्जलिपुटः। विभो साम्ब स्वामिन् परमशिव पाहीति निगदन्। विधातॄणां कल्पान् क्षणमिव विनेष्यामि सुखतः। स्तवैर्ब्रह्मादीनां जय जय वचोभिर्नियमिनां गणानां केळिभिर्मदकलमहोक्षस्य ककुदि। स्थितं नीलग्रीवं त्रिनयनमुमाश्लिष्टवपुषं कदा त्वां पश्येयं करधृतमृगं खण्डपरशुं। कदा वा त्वां दृष्ट्वा गिरिशतव भव्यां घ्रियुगलं गृहीत्वा हस्ताभ्यां शिरसि नयने वक्षसि वहन्। समाश्लिष्याघ्राय स्फुटजलजगन्धान् परिमलान् अलभ्यां ब्रह्माद्यैर्मुदमनुभविष्यामि हृदये। करस्ते हेमाद्रौ गिरिशनिकटस्ते धनपतौ गृहस्ते स्वर्भुजामरसुरभिचिन्तामणिगणे। शिरस्ते सीतांसौ चरणयुगलस्तेऽखिलशुभे कमर्धं दास्येऽहं भवतु भवदर्धं मम मनः। सारूप्यं तव पूजने शिवमहादेवेति संकीर्तने सामीप्यं शिवभक्तिधुर्यजनता साङ्गत्यसम्भाषणे सालोक्यं च चराचरात्मकतनुध्याने भवानीपते। सायुज्यं मम सिद्धमत्र भवति स्वामिन् कृतार्थोऽस्म्यहम्। त्वत्पादाम्बुजमर्चयामि परमं त्वां चिन्तयाम्यन्वहं। त्वामीशं शरणं व्रजामि वचसा त्वामेव याचे प्रभो। वीक्षां मे दिश चाक्षुषीं सकरुणां दिव्यैश्चिरं प्रार्थितां। शम्भो लोकगुरो मदीयमनसः सौख्योपदेशं कुरु। वस्त्रोद्धूतविधौ सहस्रकरता पुष्पार्चने विष्णुत गन्धे गन्धवहात्मतान्नपचने बर्हिर्मुखाद्यक्षत। पात्रे काञ्चन गर्भतास्ति मयि चेद्बालेन्दुचूडामणि शुश्रूषां करवाणि ते पशुपते स्वामिन् त्रिलोकी गुरो। नालं वा परमोपकारकमिदं त्वेकं पशूनां पते पश्यन् कुक्षिगतान् चराचरगणान् बाह्यस्थितान् रक्षितुम्। सर्वामर्त्यपलायनौषधमतिज्वालाकरं भीकरं निक्षिप्तं गरलं गलेन गिलितं नोद्गीर्णमेव त्वया। ज्वालोग्रः सकलामरातिभयदः क्ष्वेळः कथं वा त्वया दृष्टः किं च करे धृतः करतले किं पक्वजम्बूफलम्। जिह्वायां निहितश्च सिद्धगुटिका वा कण्ठदेशे भृतः। किं ते नीलमणिर्विभूषणमयं शम्भो महात्मन्वद। नालं वा सकृदेव देव भवतः सेवानतिर्वानुतिः पूजा वा स्मरणं कथा श्रवणमप्यालोकनं मादृशां। स्वामिन्नस्थिरदेवतानुसरणायासेन किं लभ्यते का वा मुक्तिरितः कुतो भवति चेत् किं प्रार्थनीयं तदा। किं भ्रूमस्तव साहसं पशुपते कस्यास्ति शम्भो भव धैर्यं चेदृशमात्मनत्सितिरियं चान्यैः कथं लभ्यते। म्रस्यद्देवगणं त्रसन्मुनिगणं नश्यत्प्रपञ्चं लयं पश्यन्निर्भय एक एव विहरस्त्यानन्दसान्द्रो भवान्। योगक्षेमधुरन्धरस्य सकलश्रेयः प्रदोद्योगिनो दृष्टादृष्टमतोपदेशकृतिनो बाह्यन्तरव्यापिनः। सर्वज्ञस्य दयाकरस्य भवतः किं वेदितव्यं मया शम्भो त्वं परमां तरङ्ग इति मे चित्ते स्मराम्यन्वहम्। भक्तो भक्तिगुणावृते मुदमृतपूर्णे प्रसन्ने मनः कुम्भे साम्ब तवाङ्घ्रिपल्लवयुगं संस्थाप्य संवित्फलम्। सत्वं मन्त्रमुदीरयन्निजशरीरागारशुद्धिं वहन् पुण्याहं प्रकटीकरोमि रुचिरं कल्याणमापादयन्। आम्नायाम्बुधिमादरेण सुमनः सङ्घाः समुद्यन्मनो मन्धानं दृढभक्तिरज्जुसहितं कृत्वा मथित्वा ततः। सोमं कल्पतरुं सुपर्वसुरभिं चिन्तामणिं धीमतां नित्यानन्दसुधां निरन्तररमा सौभाग्यमातन्वते। प्राक्पुण्याचलमार्गदर्शितसुधामूर्तिः प्रसन्नः शिव सोमः सद्गणसेवितो मृगधरः पूर्णस्तमोमोचकः चेतः पुष्करलक्षितो भवति चेदानन्दपादोनिधिः। प्रागल्भ्येन विजृम्भते सुमनसां वृत्तिस्तदा जायते। धर्मो मे चतुरङ्घ्रिकः सुचरितः पापं विनाशं गतः कामक्रोधमदादयो विगलिताः कालासुखाविष्कृताः। ज्ञानानन्त्यमहौषधिः सुफलिता कैवल्यनाथे सदा मान्ये मानसपुण्डरीकनगरे राजावतंसे स्थिते। धीयन्त्रेण वचो घटेन कविता कुल्योपकुल्याक्रमैः आनीतैश्च सदा शिवस्य चरिताम्बोरासि दिव्यामृतैः। हृत्केदारयुताश्च भक्तिकलमाः साफल्यमातन्वते दुर्भिक्षान्मम सेवकस्य भगवन् विश्वेशभीतिः कुतः। पापोत्पातविमोचनाय रुचिरैश्वर्याय मृत्युञ्जय स्तोत्रध्याननतिप्रदक्षिणसपर्यालोकनाकर्णने जिह्वाचित्तशिरोङ्घ्रिहस्तनयनश्रोत्रैरहं प्रार्थितो मामाज्ञापय तन्निरूपय मुहुर्मामेव मामेव च। गाम्भीर्यं परिखापदं घनधृतिः प्राकार उद्यद्गुण स्तोमश्चाप्तबलं घनेन्द्रियचयो द्वाराणि देहस्थितः। विद्यावस्तुसमृद्धिरित्यखिलसामग्री समेते सदा दुर्गातिप्रियदेव मामकमनो दुर्गे निवासं कुरु। मा गच्छस्त्वमितस्ततो गिरिशभो मय्येव वासं कुरु स्वामिन्नादिकिरातमामकमनः कान्तारसीमान्तरे। वर्तन्ते बहुशो मृगा मदजुषो मात्सर्यमोहादय। स्तान् हत्वा मृगया विनोदरुचिता लाभं च सम्प्राप्स्यसि। करलग्नमृगः करीन्द्रभङ्गो घनशार्दूलविखण्डनोऽस्तजन्तुः। गिरिशो विशदाकृतिश्च चेतः कुहरे पञ्चमुखोऽस्ति मे कुतो भीः। छन्दस्याखिशिखान्वितैर्द्विजवरैः संसेविते शाश्वते सौख्यापादिनिखेदभेदिनि सुधासारैः फलैर्दीपिते। चेतः पक्षिशिखामणे त्यज वृथा संचारमन्यैरलं नित्यं शङ्करपादपद्मयुगळी नीडे विहारं कुरु। आकीर्णे नखराजिकान्तिविभवैरुद्यत्सुधा वैभवैः आधौ तेऽपि च पद्मरागललिते हंसव्रजैराश्रिते। नित्यं भक्तिवधूगणैश्च राशि स्वेच्छाविहारं कुरु। स्थित्वा मानसराजहंसगिरिजानाथाङ्घ्रिसौधान्तरे। शम्भुध्यानवसन्तसङ्गिनि हृदा रामे घजीर्णश्च दाः स्रस्ता भक्तिलताश्चटा विलसिताः पुण्यप्रवाळश्रिताः। दीप्यन्ते गुणकोरका जपवचः पुष्पाश्च सद्वासना। ज्ञानानन्दसुधामरन्दलहरी संवित्फलाभ्युन्नतिः। नित्यानन्दरसालयं सुरमुनिस्वान्ताम्बुजाताश्रयं स्वच्छं सद्विजसेवितं कलुषहृत्सद्वासनाविष्कृतं। शम्भुध्यानसरोवरं व्रजमनोहंसावतंसस्थिरं किं क्षुद्राश्रयपल्वलभ्रमणसञ्जातश्रमं प्राप्स्यसि। आनन्दामृतपूरिता हरपदाम्बोजालबालोद्यता स्थैर्योपघ्नमुपेत्य भक्तिलतिका शखोपशखान्विता। उच्चैर्मानसकायमानपटलीमाक्रम्य निष्कल्मषा नित्याभीष्टफलप्रदा भवतु मे सत्कर्मसंवर्धिता। सन्ध्यारम्भविजृम्भितं श्रुतिशिरः स्थानान्तराधिष्ठितं सप्रेमभ्रमराभिराममसकृत्सद्वासनाशोभितं। भोगीन्द्राभरणं समस्तसुमनः पूज्यं गुणाविष्कृतं सेवे श्रीगिरिमल्लिकार्जुनमहालिङ्गं शिवालिङ्गितं। भृङ्गीच्चानटनोत्कटः करिमदग्राही स्फुरन्माधव ह्लादो नादयुतो महासितवपुः पञ्चेषुणा चादृतः। सत्पक्षः सुमनो वनेषु स पुनः साक्षान्मदीये मनो राजीवे भ्रमराधिपो विहरतां श्रीशैलवासी विभुः। कारुण्यामृतवर्षिणं घनविपद्ग्रीष्मच्छिदाकर्मठं विद्यासस्यफलोदयाय सुमनः संसेव्यमिच्छाकृतिं। नृत्यद्भक्तमयूरमद्रिनिलयं चञ्चज्जटामण्डलं शम्भो वाञ्छति नीलकन्धर सदा त्वां मे मनश्चातकः। आकाशेन शिखी समस्तफणिनां नेत्राकलापीनत नुग्राही प्रणवोपदेशनिनदैः केकीति योगीयते। श्यामां शैलसमुद्भवां घनरुचिं दृष्ट्वा नटं तं मुदा वेदान्तोपवने विहाररसिकं तं नीलकण्ठं भजे। सन्ध्याघर्मदिनात्ययो हरिकराघातप्रभूतानक ध्वानो वारिदगर्जितं दिविषदां दृष्टिश्चटा चञ्चला। भक्तानां परितोषबाष्पविततिः वृष्टिर्मयूरी शिवा यस्मिन्नुज्ज्वलताण्डवं विजयते तं नीलकण्ठं भजे। आद्यायामिततेजसे श्रुतिपदैर्वेद्याय साध्यायते। विद्यानन्दमयात्मने त्रिजगतः संरक्षणोद्योगिने ध्येयायाखिलयोगिभिस्फुरगणैर्गेयाय मायाविने सम्यक्ताण्डवसम्भ्रमाय जटिने सेयं नतिः सम्भवे। नित्याय त्रिगुणात्मने पुरजिते कात्यायनी श्रेयसे सत्यायादिकुटुम्बिने मुनिमनः प्रत्यक्षचिन्मूर्तये मायासृष्टजगत्त्रयाय सकलाम्नायान्तसञ्चारिणे सायं ताण्डवसम्भ्रमाय जटिने सेयं नतिः सम्भवे। नित्यं स्वोदरपूरणाय सकलानुद्दिश्य वित्ताशया व्यर्थं पर्यटनं करोमि भवतः सेवां न जाने विभो। मज्जन्मान्तरपुण्यपाकबलतस्त्वं सर्वान्तरस्तिष्ठस्येव हितेन वा पशुपते ते रक्षणीयोऽस्म्यहम्। एको वारिजबान्धवः क्षितिनभो व्याप्तं तमोमण्डलं भित्त्वा लोचनगोचरोऽपि भवति त्वं कोटिसूर्यप्रभः। वेद्यः किं न भवस्य हो घनतरं कीदृग्भवेन्मत्तमः। तत्सर्वं व्यपनीय मे पशुपते साक्षात् प्रसन्नो भव। हंसः पद्मवनं समिच्छति यथा नीलाम्बुदं चातकः कोकः कोकनदप्रियं प्रतिदिनं चन्द्रं चकोरस्तदा चेतो वाञ्छति मामकं पशुपते चिन्मार्गमृग्यं विभो। गौरीनाथ भवत्पदाब्जयुगलं कैवल्यसौख्यप्रदम्। क्रोधस्थो यहृतश्रमेण पथिकश्चायान्तरोर्वृष्टितो भीतस्वस्थगृहं गृहस्थमतिथिर्धीनः प्रभुं धार्मिकं दीपं सन्तमसाकुलश्च शिखिनं सीतावृतस्त्वं सदा चेतत्सर्वभयापहं व्रजसुखं शम्भोः पदाम्बोरुहम्। अङ्कोलं निजबीजसन्ततिरयस्कान्तोपलं सूचिका साध्वी नैजविभुं लताक्षितिरुहं सिन्धुः सरिद्वल्लभम्। प्राप्नोति यथा तथा पशुपतेः पादारविन्दद्वयं चेतो वृत्तिरुपेत्य तिष्ठति सदा सा भक्तिरित्युच्यते। आनन्दाश्रुभिरातनोति पुलकं नैर्मल्यतश्चादनं वाचा शङ्खमुखस्थितैश्च जठरापूर्तिं चरित्रामृतैः रुद्राक्षैर्भसितेन देववपुषो रक्षां भवद्भावना। पर्यङ्के विनिवेश्य भक्तिजननी भक्तार्भकं रक्षति। मार्गावर्तितपादुका पशुपते रङ्गस्य कूर्चायते गण्डूषाम्बुनिषेचनं पुररिपोर्दिव्याभिषेकायते। किञ्चिद्भक्षितमांसशेषकबलं नव्योपहारायते। भक्तिः किं न करोत्यहो वनचरो भक्तावतंसायते। वक्षस्ताडनमन्तकस्य कठिनापस्मारसम्मर्दनं भूभृत्पर्यटनं समत्सुरशिरः कोटीरसंघर्षणं कर्मेदं मृदुलस्य तावकपदद्वन्द्वस्य गौरीपते मश्चेतो मणिपादुकाविहरणं शम्भो सदाङ्गीकुरु। वक्षस्ताडनशङ्कया विचलितो वैवस्वतो निर्जराः कोटीरोज्ज्वलरत्नदीपकलिका नीराजनं कुर्वते। दृष्ट्वा मुक्तिवधूस्तनोति निभृता श्लेषं भवानीपते। यश्चेतस्तव पादपद्मभजनं तस्येह किं दुर्लभम्। क्रीडार्थं सृजसि प्रपञ्चमखिलं क्रीडामृगास्ते जनाः। यत्कर्माचरितं मया च भवतः प्रीत्यै भवत्येव तत्। शम्भो स्वस्य कुतूहलस्य करणं मश्चेष्टितं निश्चितं तस्मान्मामकरक्षणं पशुपते कर्तव्यमेव त्वया। बहुविधपरितोषबाष्पपूर स्फुटपुलकाङ्कितचारुभोगभूमिं। चिरपदफलकाङ्क्षि सेव्यमानां परमसदाशिवभावनां प्रपद्ये। अमितमुदमृतं मुहुर्दुहन्तीं विमलभवत्पदगोष्ठमावसन्तीं सदय पशुपते सुपुण्यपाकां मम परिपालय भक्तिधेनुमेकाम्। जडता पशुता कलङ्किता कुटिलचरत्वं च नास्ति मयि देव। अस्ति यदि राजमौले भवदाभरणस्य नास्मि किं पात्रम्। अर्हसि रहसि स्वतन्त्रबुद्ध्या वरिवसितुं सुलभः प्रसन्नमूर्तिः। अगणितफलदायकः प्रभुर्मे जगदधिको हृदि राजशेखरोऽस्ति। आरूढभक्तिगुणकुञ्चितभवचाप युक्तैः शिवस्मरणबाणगणैरमोघैः निर्जित्य किल्बिषरिपूद्विजयी सुधीन्द्रः सानन्दमावहति सुस्थिरराजलक्ष्मीम्। ध्यानाञ्जनेन समवेक्ष्य तमः प्रदेशं भित्त्वा महाबलिभिरीश्वरनाममन्त्रैः दिव्याश्रितं भुजगभूषणमुद्वहन्ति ये पादपद्ममिह ते शिवते कृतार्थाः। भूदारतामुदवहद्यदपेक्षया श्री भूदार एव किमतः सुमते लभस्व। केदारमाकलितमुक्तिमहौषधीनां पादारविन्दभजनं परमेश्वरस्य। आशापाशक्लेशदुर्वासनादि भेदोद्युक्तैर्दिव्यगन्धैरमन्दैः आशाशाटीकस्य पादारविन्दं चेतः पेटीं वासितां मे तनोतु। कल्याणिनं सरसचित्रगतिं सवेगं सर्वेङ्गितज्ञमनघं ध्रुवलक्षणाढ्यं चेतस्तुरङ्गमधिरुह्य चरस्मरारे नेतः समस्तजगतां वृषभाधिरूढ। भक्तिर्महेशपदपुष्करमावसन्ति कादम्बिनीव कुरुते परितोषवर्षं सम्पूरितो भवति यस्य मनस्तटाकः तज्जन्मसस्यमखिलं सफलं च नान्यत्। बुद्धित्सिरा भवितुमीश्वरपादपद्म सक्तावधूर्विरहिणीव सदा स्मरन्ती सद्भावना स्मरणदर्शनकीर्तनादि सम्मोहितैव शिवमन्त्रजपेन विन्ते। सदुपचारविधिष्वनुबोधितां सविनयां सुहृदं समुपाश्रितां मम समुद्धर बुद्धिमिमां प्रभो वरगुणेन नवोढवधूमिव। नित्यं योगि मनः सरोजदलसञ्चारक्षमस्त्वत्क्रमः शम्भो तेन कथं कठोरयमराड्वक्षः कवाटक्षतिः। अत्यन्तं मृदुलं त्वदङ्घ्रियुगलं हा मे मनश्चिन्तय त्येतल्लोचनगोचरं कुरु विभो हस्तेन संवाहये। एष्यत्येष जनिं मनोस्य कठिनं तस्मिन्नटानीति मद्रक्षायै गिरिसीम्नि कोमलपदन्यासः पुराभ्यासितः। नो चेद्दिव्यगृहान्तरेषु सुमनस्तल्पेषु वेद्यादिषु प्रायत्सत्सु शिलातलेषु नटनं शम्भो किमर्थं तव। कञ्चित् कालमुमा महेश भवतः पादारविन्दार्चनैः कञ्चिद् ध्यानसमाधिभिश्च नतिभिः कञ्चित् कथाकर्णनैः कञ्चित् कञ्चिदवेक्षणैश्च नुतिभिः कञ्चिद्दशामीदृशीं यः प्राप्नोति मुदा त्वदर्शितमना जीवन् समुक्तः खलु। बाणत्वं वृषभत्वमर्धवपुषा भार्यात्वमार्यापते घोणित्वं सखिता मृदङ्गवहता चेद्यादिरूपं दधौ त्वत्पादे नयनार्पणं च कृतवांस्त्वद्देहभागो हरिः। पूज्यात् पूज्यतरः स एव हि न चेत् को वा तदन्योऽधिकः। जननमृतियुतानां सेवया देवतानां न भवति सुखलेशः संशयो नास्ति तत्र। अजनिममृतरूपं साम्बमीशं भजन्ते यैह परमसौख्यं ते हि धन्या लभन्ते। शिव तव परिचर्या सन्निधानाय गौर्या भव मम गुणधुर्यां बुद्धिकन्यां प्रदास्ये। सकलभुवनबन्धो सच्चिदानन्दसिन्धो सदय हृदयगेहे सर्वदा संवसत्वं। जलधिमथनदक्षो नैव पातालभेदी न च वनमृगयायां नैव लुब्धः प्रवीणः। असनकुसुमभूषा वस्त्रमुख्यां सपर्यां कथय कथमहं ते कल्पयानीन्दुमौले। पूजाद्रव्यसमृद्धयो विरचिताः पूजां कथं कुर्महे पक्षित्वं न च वा किटित्वमपि न प्राप्तं मया दुर्लभम्। जाने मस्तकमङ्घ्रिपल्लवमुमा जाने न तेऽहं विभो न ज्ञातं हि पितामहेन हरिणा तत्त्वेन तद्रूपिणा। हसनं गरलं फणिकलापो वसनं चर्म च वाहनं महोक्षः मम दास्यसि किं किमस्ति शम्भो तव पादाम्बुजभक्तिमेव देहि। यदा कृताम्बोनिधिसेतुबन्धनः करस्थलाधः कृतपर्वताधिपः भवानि ते लङ्घितपद्मसम्भव स्तदा शिवार्चास्तव भावनक्षमः। नतिभिर्नुतिभिस्त्वमीश पूजा विधिभिर्ध्वान समाधिभिर्न तुष्टः धनुषा मुसलेन चास्मभिर्वा वदते प्रीतिकरं तथा करोमि। वचसा चरितं वदामि शम्भो रहमुद्योगविधासु ते प्रसक्तः मनसा कृतिमीश्वरस्य सेवे शिरसा चैव सदा शिवं नमामि। आद्या विद्या हृद्गता निर्गतासि विद्या हृद्या हृद्गता त्वत्प्रसादात् सेवे नित्यं श्रीकरं त्वत्पदाब्जं भावे मुक्तेर्भाजनं राजमौळे। दूरीकृतानि दुरितानि दुरक्षराणि दौर्भाग्यदुःखदुरहङ्कृतिदुर्वचांसि सारं त्वदीयचरितं नितरां पिबन्तं गौरीश मामिह समुद्धर सत्कटाक्षैः। सोमकलाधरमौलौ कोमलघनकन्धरे महामहसि स्वामिनि गिरिजानाथे मामकहृदयं निरन्तरं रमताम्। सारसनाते नयने तावेव करौ स एव कृतकृत्यः या ये यौ यो भर्गं वदतीक्षेते सदार्चतः स्मरति। अतिमृदुलौ मम चरणौ अतिकठिनं ते मनो भवानीश इति विचिकित्सां संत्यज शिवकथमासीद्गिरौ तथावेशः। धैर्याङ्कुशेन निभृतं रभसादाकृष्य भक्तिशृङ्खलया पुरहरचरणालाने हृदयमदेभं बधानचिद्यन्त्रैः। प्रचरत्यभितः प्रगल्भवृत्त्या मदवानेश मनः करीगरीयान् परिगृह्य नयेन भक्तिरज्वा परमस्ताणुपदं धृणं नयामुम्। सर्वालङ्कारयुक्तां सरलपदयुतां साधुवृत्तां सुवर्णां सद्भिः संस्तूयमानां सरसगुणयुतां लक्षितां लक्षणाढ्याम् उद्यद्भूषाविशेषामुपगतविनयां द्योतमानार्धरेकां कल्याणीं देवगौरीप्रिय मम कविता कन्यकां त्वं गृहाण। इदं ते युक्तं वा परमशिवकारुण्यजलधे गतौ तिर्यग्रूपं तव पदशिरोदर्शनधिया। हरिब्रह्माणौ तौ भुवि दिवि चरन्तौ श्रमयुतौ कथं शम्भो स्वामिन् कथय मम वेद्योऽसि पुरतः। स्तोत्रेणालमहं प्रवच्मि न मृषा देवा विरिञ्चादयः स्तुत्यानां गणनाप्रसङ्गसमये त्वामग्रगण्यं विदुः। माहात्म्याग्रविचारणप्रकरणे धानातुषस्तोमवधूतास्त्वां विदुरुत्तमोत्तमफलं शम्भो भवत्सेवकाः। శ్రీ శంకర భగవత్పాద విరచిత శివానందలహరి శ్లోకములు సంపూర్ణము. సర్వే జనాః సుఖినో భవంతు, సమస్త సన్మంగళాని భవంతు. శుభం.